प्रियपुत्रीवर्तनः विहाय ज्योतिषुरचिरभूतविभो रविर्विलोचनः सूर्यस्यविलोचनः अनन्तोदमुद्भोक्ता सुखदोदयः अनिर्विण्णस्य रामश्री लोकाधिष्ठानमकृतः सनातनतमः कपिलव्ययः स्वस्ति स्वस्ति अरोद्रकुण्डली चक्री विक्रम्योजितशासनः शब्दाधिकशब्दसहस्र सर्वरीकरः अक्रोरप्येसरो दक्षो दक्षिणः क्षुण्णाम्बरः विद्वत्तमो वेदभयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुष्टनाशनः वीरः रक्षणस्तन्तो जीवनः पर्यवसितः अनन्तरूपो अनन्तश्री जगन्निर्भयापहः चित्रस्रोगवीरात्मा विदिशो व्यादिशोदितः अनादिर्भोभो लक्ष्मीशवीरो ऋषराग्रहः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोधाता पुष्पः सप्रजागरः ऊर्ध्वः सत्पथाचारः प्राणः प्रणोत्पन्नः